ॐ नमो भगवते श्रीरमणाय। ॐ श्रीगणपतिमुन्ने नमः। ॐ श्री उमाये नमः। उमासहस्रं पञ्चमं शतकं सप्तदशस्तवकः। मदकरी शक्तिः चम्पकमालावृत्तम्। पापविधूतो निर्मलगङ्गा तापनिरासे चन्द्रमरीचिः भर्गपुरन्द्री हासकला मे भद्रममेश्रं कापि करोतु शिष्टकुलानां सम्मदयित्री दुष्टजनानां संशमयित्री कष्टमपारं पादजुषो मे विष्टपरागी सा विधुनोतु। नूतनभास्वबिम्बनिभाङ्घ्रिं शीतलरश्मि द्वेषिमुखाब्जां ख्यातविभूतिं पुष्पशरारे पूतचरित्रां योषितमेडे उज्ज्वलतारे व्योम्निलसन्ति सारसबन्धो भाति तपन्ति शीतलभासा चिन्तनकर्त्री पातु कुलं मे विष्टपभर्त्री। प्राणमनोवास्यस्तविभूति लोकविधातुः काचन भूतिः पुष्करपृथ्वी पावकरूपा शुष्कमघं न सा विधतातु। इष्टफलानां मम्बसमृद्ध्यै कष्टफलानां तत्क्षणधूत्यैः चेष्टितलेषु दीपितशक्तिं विष्टपभर्त्री त्वामहमीडे। भूमिरुहाग्रा स्थापितभाण्ड यो मधुपायं पायमजस्रं विस्मृतविश्वो नन्दति माता सत्र किल त्वं धाम दधासि। कोऽपि सहस्रैरेषमुखानां शेष इतीर्यः पन्नगराजः उद्गरतीदं यद्वदनेभ्यो देवि तनौ मे तद्वत पापी। पाकममे देवि भवत्या पातु महन्ता यावदुदास्या तावदियं तां मोक्षयतीशे पन्नगराजोद्गारजधारा। शाम्यति चिन्ता जीवितमस्याम् इन्द्रियसत्ताभ्यस्तमुपैति याति निरुद्धा आगलदेशे संशयमेषा मातरहन्त। गौरी महेशा प्राणसखी मां पाहि विपन्नां मातरहन्तां सा यदि जीवी देश्वरि तुभ्यं दासजनस्तामर्पयतेयं। त्वत्कृतिवीर्या शान्तिसमृद्धां मातरहन्तां शुद्धतमां मे आत्मभुजिष्यां कर्तुमिदानीं शान्तधियस्ते कोऽस्ति विकल्पः। मन्दरधारी नामृतहेतु वासुकिरचुर्नामृतहेतु मन्थनहेतु सामृतहेतु। सर्वबलात्मा सर्वपुरन्ध्रे प्राणिशरीरं मन्दरशैलो मूलसरोजं कच्छपराजः ऊनमनन्तं क्षीरसमुद्रः पुष्टगवीना वासुकिरज्जुः दक्षिणनाडी निर्जरसेना वामनाडी दानवसेना शक्तिविलासो मन्थनकृत्यं शीर्षजधारा कापि सुधोक्ता कण्ठनिरुद्धे भूरिविषाग्नौ तैजसलिङ्गा वासिहरेण त्वद्बलजातं स्वाद्वमृतं को देवि निपीय प्रीत इह स्यात् येन विभुस्ते माद्यति शर्वो यत्र शिवे त्वं क्रीडसि हृष्टा सम्मदमूलं तं मदमाद्ये वर्धय पुत्रेऽनुग्रहपात्रे यो मदमीदृं मार्गमुपेक्ष्य सर्विभुभोज्ये गर्वसमेतः आहरति श्री बाह्यसमृद्ध्या नासुरया वसोऽसुरभुक्तः काम्यति तीव्रा हेन निषेवी क्राम्यति संवित्पत्रनिषेवी भ्राम्यति हाला भाण्डनिषेवी शाम्यति शेष द्रावनिषेवी अस्तु विरेके पथ्यमफेनं वत्रमजीर्णे श्वस्तु निषेव्यम् अस्तु हितं यक्ष्मणिमद्यं संसृतिहारी देवि रसस्ते नैव महान्ता सत्त्वसमृद्धा सर्वमदेष्वा ह्यम्बचलन्तु अल्पजनानां मादकवस्तु प्राशनमीशे नाशनमुक्तं केऽपि यजन्ते यन्मधुमांसै स्वां त्रिपुरारे जीवितनाथे अत्र न यागो दूषणभागी द्रव्यससङ्गो दुष्यति यष्ट दक्षिणमार्गे सिद्ध्यति भक्त सव्यशरण्यां सिद्ध्यति वीरः ईश्वरि सव्ये नाप्यवसव्ये सिद्ध्यति दिव्ये त्वध्वनिमौनी नाचन भारो नापि जपोऽस्यां दिव्यशरण्यां भव्यतमायां केवलमम्बा पादसरोजं निश्चलमत्या मृग्यमजस्रं काचिदमूल्या चम्पकमाला वृत्तनिबद्धा मञ्जुलमाला अस्तु गणेश सेश्वरकान्ता कण्ठविलोला चम्पकमाला।